वेल्कम् टु ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः हार्दं स्वागतं व्याहरामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थराष्ट्रीयसंस्कृतविद्यापीठस्य व्याकरणविभागे आचार्यः अस्मि। सम्प्रति नागेशोपाध्यायप्रणीत वैयाकरणसिद्धान्तलघुमञ्जूषां समाश्रित्य यत् 15 पत्रं प्रवृत्तं सुवर्थविचारसम्बद्धं तत्र कर्तृकर्मणोः कृति इति सूत्रसम्बद्धतया तृतीयः पाठः भविष्यति। अस्य पाठस्य मुख्याः अंशाः सन्ति यथा प्रस्तावना, उपोद्घातः, योऽसौ कृतकटयोरभिसम्बन्धः इति भाष्यार्थविवरणम्, अत्र वाक्यपदीयग्रन्थप्रामाण्यं, दीक्षितहरदत्तमतनिराकरणं, कृतपूर्वीकटम् इत्यत्र कृदन्ते शक्तिग्रह अभावः, पाठस्य सारः इत्येते अंशाः अस्मिन् पाठे मुख्याः सन्ति। अतीते पाठे कर्तृकर्मणोः कृति इत्यादीनां सूत्राणां लाक्षणिकानुशासनत्वं यैः नैयायिकैः मीमांसकैश्च प्रोक्तं तत् महता प्रबन्धेन निराकृतं श्रीमता नागेशोपाध्यायेन। अयमेकः अंशः। ततः अस्मिन् सूत्रे कृति इति पदं सत्सप्तम्यन्तं न तु अधिकरणसप्तम्यन्तम् इत्यंशः विचारितः। एवं तिङन्ते कृदन्ते च कर्मणः आकाङ्क्षायां किञ्चित् तत्र भेदः अस्ति। तिङन्ते कर्मणः आकाङ्क्षायां किम् इति शब्देन प्रयोगः भवति, कृदन्ते तु कस्य इति तत्र षष्ठ्यन्तेन प्रयोगः भवति। तदनन्तरं कृद्ग्रहणात् यत्र क्रियोपस्थितो कृदन्तशक्तिज्ञानं सहकरोति तत्रैव षष्ठी इति। कृतपूर्वी शब्दस्य साधुत्वे शङ्का, भाष्यप्रामाण्येन तद्निराकरणम् एवमाद्याः अंशाः अतीते पाठे विचारिताः। अद्यतनपाठस्य उपोद्घातत्वेन कांश्चन अंशान् प्रस्तौमि। प्रकृतसूत्रे भाष्ये योऽसौ कृतकटयोरभिसम्बन्धः इति पतञ्जलिमहाशयस्य यानि वाक्यानि सन्ति तेषां वाक्यानाम् अर्थविवरणं, तत्र भर्तृहरेः कारिकाणाम् उपष्टम्भकता, कृतपूर्वीकटमित्यत्र कृदन्तशक्तिज्ञानस्य असहकारेण षष्ठीविभक्तिः न भवतीति, कृति किम् इत्युक्ते तद्धिते मा भूदित्यस्य तद्धिताधिक्ये मा भूत् इति दीक्षितमहाशयस्य मतस्य निराकरणं, ततः अस्मिन् सूत्रे कृद्ग्रहणं चिन्त्यप्रयोजनम् इति वदतः हरदत्तस्य मतस्य निराकरणम्, अन्ते पाठस्य सारः इत्येवमाद्याः अंशाः अत्र पाठे प्रस्तोष्यन्ते। तत्र लघुमञ्जूषायां प्रकृतसूत्रस्थभाष्यसम्बद्धाः पङ्क्तयः समुद्धृताः। कथम् इत्युक्ते किञ्च योऽसौ कृतकटयोरभिसम्बन्धः सामानाधिकरण्यरूपः सः उत्पन्ने तद्धितप्रत्यये निवर्तते इति च भाष्ये उक्तम्। तेन तद्धिते अकुरुते कृतः कटः इत्येव इति ध्वनितम्। अत एव कटं क्रियते इति न। ततः पूर्वं कृतम् अनेन इत्यर्थे
पूर्वादिनिः इति तद्धिते कृते पश्चात् फलाश्रयाकाङ्क्षायां कटमित्यादेर्विशेषकर्मणः अन्वयः एतेन असामर्थ्यात् तद्धितो न स्यात् इत्यपास्तम् तद्धितोत्पत्तिकाले असामर्थ्याभावात् कारकान्वयः गुणभूतक्रियायामपि इति स्पष्टमेव इत्येवं नागेशोपाध्यायस्य पंक्तयः विवरणं दीयते। कुरुतः कटः अनेन इति वाक्ये कृञ् धातूत्रं यः निष्ठायितसूत्रेण विहितः क्तप्रत्ययः अयं क्तप्रत्ययः कर्मार्थकः। कदा? वाक्यावस्थायां कुरुतः पूर्वं कटः अनेन इति वाक्यावस्थायां कुरुतः इत्यत्र यः क्तप्रत्ययः श्रूयते अयं क्तप्रत्ययः कर्मार्थकः। कर्तृनिष्ठव्यापारजन्यफलाश्रयाभिन्नः कटः इति सामानाधिकरण्यं। नाम कर्मणा कटस्य सामानाधिकरण्यम्। उदाहरणार्थं कुरुतः कटः पूर्वम् अनेन नाम केनचित् चैत्रेण इति चिन्तयामः। कर्ता चैत्रः, तन्निष्ठः यः व्यापारः तज्जन्य नाम कटनिर्माणानुकूलो व्यापारः तज्जन्यं यत् फलं कटनिर्माणं तदाश्रयः कटः एतावत् कटाभिन्नः इत्येवं रीत्या अभेद सामानाधिकरण्यम् अत्र भवति। योऽसौ कृतकटयोः इत्यादि भाष्य वचनेन अयमर्थो लभ्यते। सः नाम योऽसौ कृतकटयोः अभिसम्बन्धः सः इत्युक्ते सामानाधिकरण्यरूपः कृतकटयोः अभिसम्बन्धः इत्यर्थः। उत्पन्ने प्रत्यये नाम उत्पन्ने तद्धितप्रत्यये नाम पूर्वादिनिः इत्यनुवर्तमाने सपूर्वाच्यैतसूत्रेण यः तद्धितप्रत्ययः उत्पन्नः तस्मिन् तद्धितप्रत्यये उत्पन्ने सति निवर्तते। किं निवर्तते? सामानाधिकरण्यरूपः कृतकटयोरभिसम्बन्धः निवर्तते। अनेन कृतपूर्वी इत्यत्र वृत्तिघटकः कृतशब्दः भावक्तान्तः। कर्मार्थकत्वे सम्बन्धस्य अनुवर्तनात् निवर्तते इत्यसङ्गतं स्यात्। भाष्ये किमुक्तम्? उत्पन्ने प्रत्यये तत् निवर्तते। कृतकटयोरभिसम्बन्धः सामानाधिकरणरूपः निवर्तते इत्युक्तं। कदा इदं वक्तुं शक्यते इत्युक्ते कृतपूर्वीकटम् इत्यत्र कृत इति क्तप्रत्ययस्य कर्मार्थकत्वे न किन्तु भावार्थकत्वे एव। कर्मार्थकत्वे सम्बन्धस्य अनुवर्तनात् निवर्तते इत्यसङ्गतं स्यात्। वृत्तावपि कृतशब्दस्य कर्मार्थकत्वे नाम कृतपूर्वी वृत्तावपि इत्युक्ते तद्धितवृत्तावपि कृतशब्दस्य कर्मार्थकत्वे कर्मणः अभिधानात् नाम कृतपूर्वी इत्यत्र चिन्तयामः। कृत इत्यत्र यः क्तप्रत्ययः तेन कर्म अभिहितं चेत् तर्हि अनभिहिते कर्मणि द्वितीय अत्र कर्म अभिहितमिति हेतुः द्वितीया न स्यात् इति दोषः तदवस्थ एव स्यात्। कदा? कृतपूर्वी इत्यत्र श्रूयमाणः क्तप्रत्ययः कर्मार्थकः इति चेत् द्वितीया न स्यात् इति दोषः तदवस्थः। एवं सति भाष्यमतङ्गसं स्यात्। अतः वृत्तौ भावार्थकत्वेन वृत्तौ श्रूयमाणः यः क्तप्रत्ययः निष्ठायितसूत्रेण सह भावार्थक इति हेतोः कर्मणः अनभिधानात् क्तप्रत्ययेन भावः अभिहितः न तु कर्म इति हेतोः अनभिधाधिकारोक्ता द्वितीया विभक्तिः तत्र प्रवर्तते। तत्र द्वितीयां बाधित्वा या षष्ठी विभक्तिः प्राप्ता तस्याः षष्ठेः वारणाय कृद्ग्रहणम् आवश्यकम् इति भाष्यकाराणाम् आशयः। एवञ्च
वाक्ये नम कुरुतः पूर्वं कटः अनेन इति वाक्ये कर्मक्तान्तः कृतशब्दः वृत्तौ तु नम कृतपूर्वी इत्यत्र तु भावे अयं कृतशब्दः कृतप्रत्ययः भावे अकृते तद्धिते एव उभयोः सामानाधिकरण्यं पूर्वमुक्तं तद्धिते कृते तु न सामानाधिकरण्यम् इति भाष्यकाराणाम् आशयः कृतपूर्वी कटमित्यत्र कर्मणः अविवक्षया अकर्मकत्वेन भावेक्तः अत्र अस्मद् गुरुचरणाः एवम् अभिप्रयन्ति नागेशभावप्रकाशे कृतपूर्वी कटम् इत्यत्र कर्मणः अविवक्षया अकर्मकत्वेन भावेक्तः तेन कर्मणः अनभिधानात् द्वितीया कट अनपेक्षत्वात् वृत्तिरपि सापेक्षम् असमर्थम् अत्र तु अनपेक्षत्वात् वृत्तिरपि सिद्ध्यति तद्धितोत्पत्तेः परं फलाश्रयाकाङ्क्षायां कटस्य कर्मत्वेन द्वितीया भक्तिः तत्र भवत्येव अत्र गुरुचरणाः वदन्ति अत्र विमर्शकाः प्रतिघटन्ते यदि अविवक्षा पुनः विवक्षा नैव कार्य भवद्भिः किमुच्यते कृञ्धातुः सकर्मकः सकर्मकस्यापि कृञ्धातोः कर्मणः अविवक्षायाम् अकर्मकत्वम् आश्रित्य भावे तप्रत्ययः क्रियते महान् सन्तोषः किन्तु तदनन्तरं यदा तद्धितप्रत्ययः इनिप्रत्ययः निष्पन्नः तदनन्तरं पुनः कर्मणः विवक्षा क्रियते इति कथमिदं यदि अविवक्षा पुनः विवक्षा नैव कार्या यदि तथा भवद्भिः क्रियते चेत् महान् दोषः आयाति कथमित्युक्ते दोषः उक्तः कटं क्रियते चैत्रेण इति प्रयोगः स्यात् वस्तुतः कटः क्रियते चैत्रेण अत्रापि एवमेव क्रियते कृञ्धातुः सकर्मकः सकर्मकस्य तस्य धातोः कर्मणः अविवक्षायां क्रियते इत्यत्र भावे तिङ् विधीयते तदनन्तरं कर्मणः विवक्षायां यथा कृतपूर्वी कटम् इति वर्तते तद्रीत्या अत्रापि कटम् इति कटशब्दोत्तरं द्वितीया भक्तिः स्यात् कटं क्रियते चैत्रेण घटं क्रियते चैत्रेण इत्येवमाद्याः अनिष्टाः प्रयोगाः भवेयुः यतोहि तद्धिते अकृते सामानाधिकरण्यमेव अत्र न तद्धितप्रसङ्गः भोः तद्धिते अकृते तु तत्र तु तद्धितप्रत्ययः अस्ति गुरुचरणाः वदन्ति कुत्र कृतपूर्वी इत्यत्र तु इनि प्रत्ययः तद्धितः अस्ति तद्धिते अकृते तु सामानाधिकरण्यमेव अतः अत्र न तद्धितप्रसङ्गः इति हेतोः करोत्यर्थस्य कडशब्दार्थस्य च सामानाधिकरण्यमेव अस्ति तदुक्तरीत्या विमर्शकैः उक्तरीत्या क्तः भावे द्वितीया कर्मणि इति सामानाधिकरण्यं भज्येत अतः विमर्शकानाम् उक्तिः न साध्वीति ततः शङ्का कर्मणः अविवक्षायां भावे क्तप्रत्यये सति कटम् इति द्वितीया कथं भवद्भिः किमुक्तं कर्मणः विवक्षा अतएव भावे क्तः कृतः अङ्गीक्रियते तर्हि कर्म एव नास्ति तर्हि द्वितीया भक्तिः कथं चेत् समाधानोच्यते पूर्वं कृतम् अनेन इत्यर्थे इनि प्रत्यये कृते फलस्य आश्रयाकाङ्क्षा भवति अतएव भाष्यम् अस्ति च करोतेः कटेन सामर्थ्यम् इति कृत्वा द्वितीया भविष्यति विशेषार्थिना च विशेषो अनुप्रयोक्तव्यः कृतपूर्वी किं कटम् इत्युक्तम् नाम
फलाश्रयाकाङ्क्षा यदा भवति इति प्रत्यये कृते तदानीं सकर्मकत्वात् तत्र द्वितीया भक्तिः भवत्येव। कर्मणः अविवक्षा इति पदम् असकृदागतं। किं नाम कर्मणः अविवक्षात्वं नाम इति चेत् कर्मविशेषस्य अन्वय अविवक्षा इत्यर्थः। एतादृशी अविवक्षा क्वचित् स्थलेषु सार्वत्रिकी भवति, नाम नित्या भवति। क्वचित्तु न तथा। यथा उदाहरणानि पश्यामः, किरातार्जुनीये सखिं सखा साधुन शास्ति योधिपं हितान्नयः संशृणुते सखिं प्रभुः सदानुकूलेषु कुर्वतेर्तुं नृपेष्वमात्येषु च सर्वसम्पदः इति। अत्र युधिष्ठिरं प्रति वनेचरस्य उक्तिः एषा। किरातार्जुनीयस्य मल्लिनाथप्रणीतव्याख्यानं प्रसिद्धं वर्तते घण्टापथाभिधानकं। तत्र सः वदति न संशृणुते, नाम न शृणोति, हितम् इति शेषः, अकर्मकत्वं वैवक्षिकम् इति। अत्र जाग्रते पश्यन्तु, अकर्मकत्वं वैवक्षिकं नाम कथमित्युक्ते विवक्षावशादत्र अकर्मकत्वं सम्पन्नम् इति। क्वचित्तु कार्यप्रवृत्तिवेलायाम् अविवक्षा, पश्चात्तु कर्मणः विवक्षा, यथा कृतपूर्वे कृतम्। एतावता किं जातम्, अविवक्षा द्वेधा वर्तते। कथमित्युक्ते नित्यम् अविवक्षानाम् अविवक्षा एव। यथा इतः पूर्वमुक्तं हितान्नयः संशृणुते सखिं प्रभुः इत्यत्र। क्वचित्तु नित्यमेव, यथा कृतपूर्वी कटमित्यत्र। अत्र प्रश्नः, कटादेः कारकस्य कृञर्थे अन्वयः न स्यात्। कुतः इत्युक्ते कृञर्थस्य गुणीभूतत्वात्। नाम तत्र वाक्यं कथं वर्तते, कृतपूर्वी कटम् इति। इदानीं जाग्रते श्रूयतां, कुरुत इति शब्दः यः वर्तते क्तान्तः, तत्र यः कृञ्धात्वर्थः स तु गुणीभूतः। तिङन्ते कुर्दन्ते च अयमेव भेदः। कुर्दन्ते व्यापारस्य प्राधान्यं नास्ति, तिङन्ते तु व्यापारस्य प्राधान्यं। प्रकृते कुरुत इति शब्दः कृदन्तः, अतः कृञर्थस्य गुणीभूतत्वात् गुणीभूतक्रियायां कथं कटादेः अन्वयः इति। समाधानोच्यते, भोः गुणीभूतक्रियायामपि कारकाणाम् अन्वयः अस्त्येव। यथा ओदनस्य पाचकः इति। भौदुक्तरीत्या पाचकः इत्यत्र पच धातोः परत्वेन णुल् तृतीयोः सूत्रेण णुल् प्रत्ययः क्रियते। अकादेशः अतुपधावृद्धिः पाच अकपाचक। अत्र कृदन्तमिदं। कृदन्ते कर्तुरेव प्राधान्यं भवति, व्यापारस्य अप्राधान्यं। किन्तु ओदनस्य पाचकः इत्यत्र ओदनकर्मकः यः पाकः तत्कर्ता इत्येवं नाम पाचकः इत्यत्र गुणीभूता या पाकक्रिया, तस्यामपि गुणीभूतायां क्रियायाम् ओदनस्य अन्वयः अस्त्येव। तद्वत् प्रकृतेऽपि कुत्र कृतपूर्वीकटमित्यत्रापि गुणीभूतयामपि क्रियायां कटादेः अन्वयः भवत्येव। भाष्यमेवमस्ति, अस्ति च करोतेः कटेन सामर्थ्यम् इति द्वितीया भविष्यति इति। अत्र करोतेः इत्युक्तम् इक्स्तिपो धातुनिर्देशे इति वार्तिकेन तत्र धातुनिर्देशे स्त्युप् प्रत्ययः उक्तः। कृञर्थ
अर्थे कटस्य अन्वयः भवत्येव। अत्र प्रसंगात् वाक्यपदीयमपि प्रमाणतया स्वीकृतं श्रीमता नागेशोपाध्यायेन। नाम एतद्भाष्यस्य व्याख्यानपरत्वेन श्रीमता भर्तृहरिणा तिस्रः कारिकाः उक्ताः, ताः अनेन उद्धृताः। कथम् इत्युक्ते विशेषकर्मसम्बन्धे निर्भुक्तेऽपि कृतादिभिः विशेषनिरपेक्षोऽन्यः कृतशब्दः प्रवर्तते। अकर्मकत्वे सत्येवं तान्ते भावाभिधायिनि ततः क्रियावता कर्त्रा योगो भवति कर्मणाम्। अविग्रहगतादिस्था यथा ग्रामादिकर्मभिः क्रिया संबध्यते तद्वत् कृतपूर्व्यादिषु स्थितिः इति तिस्रः कारिकाः। एतासां कारिकाणाम् अर्थः इदानीं विचार्यते। कटादयः कथं कर्मत्वेन अन्वयन्ति इति प्रश्नस्य समाधानमुक्तं भगवता पतञ्जलिना। तत्समाधानमेव कारिकारूपेण अत्र उच्यते श्रीमता भर्तृहरिणा। तत्र आद्या कारिका एवमस्ति, विशेषकर्मसम्बन्धे निर्भुक्तेऽपि कृतादिभिः विशेषनिरपेक्षोऽन्यः कृतशब्दः प्रवर्तते इति। कृतादिभिः नाम पूर्वं कृतः कटः अनेन इति वाक्ये कृत इत्यादयः ये शब्दाः सन्ति क्तान्ताः तैः विशेषकर्मसम्बन्धे नाम कटादि विशेषकर्मसम्बन्धे निर्भुक्तेऽपि नाम अनुभूतेऽपि विशेषनिरपेक्षः इत्युक्ते कर्मविशेषापेक्षारहितः अन्यः कृतशब्दः प्रवर्तते। कुत्र इत्युक्ते वृत्तौ इति। द्वितीया कारिका अकर्मकत्वे सत्येवं क्तान्ते भावाभिधायिनि ततः क्रियावता कर्त्रा योगो भवति कर्मणाम् इति। कारिकायाम् एवम् इति वर्तते। एवं नाम अनया रीत्या अकर्मकत्वे सति नाम धातोः अकर्मकत्वे सति तत् क्तान्तं नाम कृता इत्येतत् क्तान्तं कुत्र कृतपूर्वीकटमित्यत्र। भावाभिधायि इत्युक्ते भावार्थम् अभिधत्ते। ततः तस्माद्धेतोः क्रियाकर्त्रा नाम व्यापाराश्रयेण कर्त्रा कर्मणां कटादीनां योगो भवति नाम सम्बन्धः भवति इत्यर्थः। तृतीया कारिका अस्ति यथा अविग्रहगतादिस्था यथा ग्रामादिकर्मभिः क्रिया संबध्यते तद्वत् कृतपूर्व्यादिषु स्थितिः इति। वृत्तौ नाम कृतपूर्वी इति वृत्तौ क्रिया कर्त्रा संलग्ना नाम कृतः पूर्वं कटः अनेन क्रिया कर्त्रा संलग्ना पृथक्तया न दृश्यते इत्यंशः सदृष्टान्तम् अनया कारिकया उच्यते। कथमित्युक्ते कारिकायां गतादिस्था इति वर्तते। नाम गतः स्थितः भुक्तः पठितः इत्येमादिषु इत्यादौ स्थिता अविग्रह इत्युक्ते आकृतिशून्या क्रिया ग्रामादिकर्मभिः ग्रामम् इत्यादिभिः यथा संबध्यते नाम गतः इत्युक्ते सति झटिति कर्मणः आकाङ्क्षा भवति। एतावत् ग्रामादिभिः कर्मभिः गतः इत्यत्र विद्यमाना क्रिया यथा संबध्यते तद्वत् कृतपूर्वी इत्यत्रापि कटशब्दार्थस्य सम्बन्धः भवति। तद्वत् कृतपूर्व्यादिषु नाम कृतपूर्वी इत्यादिषु प्रयोगेषु स्थितिः नाम
क्रिया संबध्यते इति एतासां तिसॄणां कारिकाणां प्रतिपदार्थः। अयमत्र सारः भवति कृतपूर्वीकटम् इत्यत्र कर्मणः अविवक्षया धातोः अकर्मकत्वात् भावे क्तः। अतः कर्मणः अनभिधानात् कटशब्दात् द्वितीया उपपद्यते। तस्य बहिर्भूतकटादिना सम्बन्धात् असामर्थ्याभावेन समासोऽपि भवति तद्धितोऽपि भवति। तद्धितोत्पत्त्यनन्तरम् उत्पत्तिरूपफलाश्रयाकाङ्क्षायां कटः कर्मत्वेन अन्वेति। इत्थम् अस्य वाक्यस्य साधुत्वात्। एतावता कुतः अयं प्रयासः इत्युक्ते अतीतपाठादारभ्य अस्मिन् पाठे एतावत्पर्यन्तम् अग्रेपि केवलं कृतपूर्वीकटम् इति वाक्यस्य साधुत्वप्रदर्शनार्थम् अयं व्यापारः। अनया नाम महाभाष्यरीत्या वा वाक्यपदीयरीत्या वा नागेशोपाध्यायरीत्या वा कृतपूर्वीकटम् इत्यस्य साधुत्वं प्रतिपादितं। यदा साधुत्वं प्रतिपादितं कर्मणः आकाङ्क्षायां द्वितीया भक्तिः प्रवृत्ता, किन्तु तां द्वितीया भक्तिं बाधित्वा प्रकृतसूत्रेण इदानीं कर्तृकर्मणोः तावदेव अस्ति, तेन सूत्रेण षष्ठीविभक्तिः प्राप्ता। नाम कृतपूर्वीकटस्य इत्येवं रीत्या वस्तुतः न वक्तव्यं, किन्तु एवं रीत्या षष्ठीविभक्तिः प्राप्तायाः तस्याः षष्ठ्याः निवृत्तये अस्मिन् सूत्रे कृति इत्युक्तम् इति नागेशोपाध्यायस्य आशयः इति। एवं स्थिते तण्डुलस्य पाकः इत्यत्र कृतपूर्वीकटम् इत्यत्र च उभयोर्मध्ये अस्ति महदन्तरम् इति निरूप्यते। प्रकृते नाम कृतपूर्वीकटम् इत्यत्र जाग्रते पश्यन्तु, कुरु धातु क्त प्रत्यय पूर्वशब्द इनि प्रत्ययशक्तिज्ञानसह कृत तद्धितान्तशक्त्यैव पूर्वकालक्रियाकर्तॄणां परस्परविशिष्टानां बोधः, न तु कृदन्तशक्तिज्ञानमपि तत्र सहकारी। नाम कृतपूर्वी इत्यत्र चत्वारः अंशाः सन्ति। डुकुरीकरणे इति धातुः, तस्मात् धातोः निष्ठा इति सूत्रेण प्रत्ययः विहितः भावे। ततः परं पूर्व इति शब्दः अस्ति। तदनन्तरं सपूर्वाचेति सूत्रेण इतः इनि प्रत्ययः एतेषां चतुर्णां समुदायः वर्तते कृतपूर्वी इत्यत्र। अत्र कृधातु क्तप्रत्यय पूर्वशब्द इनि प्रत्यय शक्तिज्ञानसह कृत तद्धितान्तशक्त्या एव पूर्वकालक्रियाकर्तॄणां परस्परविशिष्टानां बोधः। नाम तद्धितप्रत्ययः सम्पन्नः, तदानीं तद्धितान्ते या शक्तिः वर्तते तया शक्त्या एव अर्थबोधनशक्तिः, तया शक्त्या एव पूर्वकालक्रियाकर्तॄणां परस्परविशिष्टानां बोधः भवति। एतावता न तु कृदन्तशक्तिज्ञानमपि तत्र सहकारी। कुरुत इत्यत्र यः क्तप्रत्ययान्तः शब्दः वर्तते तत्तु ईषदपि अत्र शाब्दबोधे न सहकरोति। अन्यत्र कुर्यः क्तस्य भावार्थकत्वाभावेन कृतः पूर्वं कटः अनेन इत्यर्थः, अन्यत्र नाम वाक्ये इत्यर्थः। अन्यत्र नाम वृत्तेः एवं वाक्यस्य च अयमेव भेदः। अन्यत्र इत्युक्ते वाक्यावस्थायां कुरीधातूत्रं विहितस्य क्तप्रत्ययस्य कर्मार्थकत्वेन भावार्थकत्वाभावेन तदन्तमात्रस्य पृथक् शक्तिग्रहे मानाभावात्। चतुर्णाम् एकार्थी भावे द्वयोरपि सह अस्त्येव इति
नात्र कृतः असाधुत्वम्। एतावता किं जातम् इत्युक्ते यद्यपि कृतपूर्वी इत्यत्र कृता इति कृदन्तशब्दः श्रूयते, किन्तु तस्मात् शक्तिग्रहः अत्र नैव भवति। किन्तु एतेषां चतुर्णां मेलनेन तद्धितान्तादेव समुदायादेव शक्तिग्रहः भवति, न तु केवलं कृत इति क्तान्तेन इति। एवं स्थिते शब्दकौस्तुभे दीक्षितमहाशयाः एवम् अभिप्रयन्ति। कृत्येव यथा स्यात्, ನಾವು ಪ್ರಕೃತ ಸೂತ್ರ ವ್ಯಾಖ್ಯಾವಸರೆ कृत्येव यथा स्यात् तद्धिताधिक्ये मा भूत् इति कृद्ग्रहणम्। व्याकरणं प्राज्ञः प्रज्ञादिभ्यश्च इति स्वार्थे अण्। एवञ्च वदतां मते ओदनस्य पाचकतमः इत्यत्रापि षष्ठी न इति लभ्यते। कृतपूर्वी इतिवत् कर्तव्यपूर्वी इत्यादेः अभ्युपगमे तु तव्यदाद्यन्तेन समासादिना कृते कृद्ग्रहण व्यावर्त्यतापि संभवति। भाष्यन्तु इह उदासीनमेव इत्यभियुक्तप्रयोगाः अन्वेषणीयाः इति शब्दकौस्तुभे दीक्षितमहाशयाः प्रतिपादयन्ति। नाम तेषाम् अभिप्रायस्य सारः कः इत्युक्ते ओदनस्य पाचकतमः इति केचन प्रयोगं कुर्वन्ति, सः प्रयोगः न साधुरेव। एवमेव कृतपूर्वी इत्यत्र यथा असाधुत्वं तत्रापि, अतः एतादृशप्रयोगाः अन्वेषणीयाः कुत्रापि न सन्ति इति। अत्र एतद्विषये भाष्ये किमपि नोक्तम् इति ते वदन्ति। भाष्यन्तु इह उदासीनमेव, नाम ताटस्थ्यं भाष्यकारैः प्रदर्शितम् इति ते अभिप्रयन्ति। अत्र दीक्षितमहाशयस्य मतं निराकृतं नागेशोपाध्यायेन। तण्डुलानां पाचकतरः इत्यादौ तु न दोषः, पाचकादिशक्तिज्ञानसहकारेणैव समुदायादुपस्थितेः। भोः, कृतपूर्वी कटम् इत्यत्र यः कृतपूर्वी शब्दः श्रूयते तद्धितान्तः, तण्डुलानां पाचकतरः इत्यत्र यः पाचकतरी तद्धितान्तशब्दः श्रूयते, उभयोर्मध्ये अस्ति बहु वैलक्षण्यं। कथम् इत्युक्ते कृतपूर्वी इत्यत्र यः क्तप्रत्ययः वर्तते, क्तप्रत्ययान्तः शब्दः यः वर्तते, तत् घटकः यः कृत इति शब्दः, तस्मात् शक्तिग्रहः नैव भवति। पाचकतरः इत्यत्र तथा नास्ति। अतिशयेन पचति इति पाचकतरः, नाम पाचक इति पचधातोः नुल् प्रत्यये कृते सति पाचक इति शब्दः निष्पन्नः। तदनन्तरं द्विवचन विभज्योपपदे तरवीयसुनविसूत्रेण तरप्रत्ययः कृतः। अतः पाचकः इत्युक्ते यावान् अर्थः, पाचकतरः इत्युक्तेपि स एव अर्थः। अतः पाचकतर इति समुदाये शुद्धः पाचक इति कृदन्तशब्दः यः वर्तते, तस्मात् शक्तिग्रहः जायते एव कृदन्तात्। यदा कृदन्ते शक्तिग्रहः भवति तदानीम् अवश्यं तण्डुलानां पाचकतरः इति प्रयोगः भवत्येव, तत्र न कोऽपि दोषः इति नागेशोपाध्यायस्य आशयः। नाम दीक्षितमतनिराकरणपरः नागेश आशयः। एवं स्थिते अत्र पदमञ्जरीकारः हरदत्तमहाशयः एवम् अभिप्रयति। अथ तु वस्तुतः निष्ठान्ते पदे धातुवाच्यक्रियापेक्षे ये कर्तृकर्मणि तयोः प्रतिषेधः। तथा सति नेदं कृद्ग्रहणं प्रयोजनं तेन एतदपि निरस्तम् इत्याद्युक्त्वा
तदेतत् कृद्ग्रहणं चिन्त्यप्रयोजनम् इत्युक्तं। नाम हरदत्तमहाशयस्य आशयः कः इत्युक्ते कृतपूर्वी इति वर्तते, तत्र कृत इति शब्दः निष्ठान्तः वर्तते। तेन यथा विष्णुना हताः दैत्याः इत्यत्र निष्ठान्तेन योगे षष्ठीविभक्तिः न प्रवर्तते, नाम नलोकाविदसूत्रनिषेधः, तद्रीत्या अत्रापि षष्ठी वारयितुं शक्यते एव। अतः कृद्ग्रहणम् अनावश्यकमेव इत्युक्त्वा इतोपि किञ्चित् तत्र प्रकरणात् बहु उक्त्वा तदेतत् कृद्ग्रहणं चिन्त्यप्रयोजनम् इत्युक्तं। चिन्त्यप्रयोजनं नाम कृद्ग्रहणं किमर्थमुक्तम् इति चिन्त्यं, चिन्तनीयं, नाम किमपि प्रयोजनं नास्ति इत्येव तेषाम् आशयः। अत्र हरदत्तमतमपि निराकृतं श्रीमता नागेशोपाध्यायेन। कथमुक्तम्? एतेन निष्ठान्तत्वात् अत्र कृद्ग्रहण अभावेपि षष्ठी निषेधेन तदप्राप्तिः इत्यपास्तम् निष्ठान्तशक्तिज्ञानसहकारेण उपस्थितक्रियान्वयिनोरेव तेन निषेधात् इति। नाम निष्ठान्तत्वात् नाम कृत इति शब्दः निष्ठान्तः अस्ति तत्र। कृतपूर्वीकटम् इत्यत्र प्रतिषेधेन नलोकावे निष्ठा कदर्थतृणात् निषेधेन तदप्राप्तिः षष्ठ्यप्राप्तिः इति यदुक्तं हरदत्तमहाशयेन तत् अपास्तं, नाम हरदत्तोक्तम् अपास्तम्। कुतः इत्युक्ते निष्ठान्तपदशक्तिज्ञानसहकारेण उपस्थितक्रियान्वयिनोरेव तत्र निषेधः। यथा पूर्वमुक्तं हरिणा दैत्याः हताः, दैत्यान् हतवान् हरिः इत्येवमानेषु स्थलेषु क्रियोपस्थितौ कृदन्तशक्तिज्ञानस्य सहकारे षष्ठी भवति। पूर्वमुक्तम् ओदनस्य पाचकः इति। कृतपूर्वीकटम् इत्यत्र तु न तथा। नाम न तथा नाम कोऽर्थ इत्युक्ते कृतपूर्वी इति यः तद्धितान्तशब्दः श्रूयते तद्घटकः यः कृत इति कृदन्तः शब्दः तत्र क्रियायाः उपस्थितौ कृदन्तशक्तिज्ञानं न सहकरोति इति हेतोः तत्र षष्ठी न प्रवर्तते इति आशयबोधनार्थं सूत्रे कृद्ग्रहणम् आवश्यकम् इति। अनया रीत्या अस्मिन् पाठे योऽसौ कृतकटयोरभिसम्बन्धः इति भाष्यकाराणां याः पङ्क्तयः तासां पङ्क्तीनाम् अर्थविवरणं कृतं। गुणभूतक्रियायामपि कारकाणाम् अन्वयः भवति, यथा तण्डुलानां पाचकः इत्यत्र ओदनस्य पाचकः इत्यत्र वा। तदनन्तरं वाक्यपदीयप्रामाण्येन योऽसौ कृतकटयोरपि सम्बन्धः इति भाष्यार्थः विवृतः तिसृभिः कारिकाभिः। यत्र क्रियोपस्थितौ कृदन्तशक्तिज्ञानं सहकरोति तत्रैव षष्ठी, यत्र तु न सहकरोति तत्र षष्ठी न इत्युक्तम्। अस्मिन् अवसरे दीक्षितमहाशयस्य हरदत्तमहाशयस्य च मतं निराकृतम् इत्येवमाद्याः अंशाः अस्मिन् पाठे विस्तरेण विचारिताः इति शम्।